प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामद्दसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुरार्धकं लम्बोदरं पञ्चम षष्ठमे विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसञ्जयं पठेन्नर च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थि लभते विद्यं धनाद्धि लभते धनं पुत्राद्धि लभते पुत्रं मोक्षाद्धि लभते गतिं जपे गणपतिस्तोत्रं षड्मिमसे फलं लभ संवत्सरेण सिद्धिं च लभत नात्र संशय अष्टोभ्य ब्राह्मणो भक्त्या लिखित्या या समर्पयात् तस्य विद्या भवस्तर्वगणेशस्य प्रसादता। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामद्दसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुरार्धकं लम्बोदरं पञ्चमं षष्ठ विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसञ्जयं पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थि लभते विद्यं धनाद्धि लभते धनं पुत्राद्धि लभते पुत्रं मोक्षाद्धि लभते गतिं जपे गणपतिस्तोत्रं षड्मिमसे फलं लभ संवत्सरेण सिद्धिं च लभते नात्र संशय अष्टोभ्य ब्राह्मणो भक्त्या लिखित्या या समर्पयत् तस्य विद्या भवस्तर्व गणेशस्य प्रसादतः। श्री संकटनाशन गणेश स्तोत्रम्।